अस्य श्री कीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुपछन्दः श्रीमहासरस्वतीदेवता श्रीजगदम्बा प्रीत्यर्थं सप्तशति पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकं सोऽपि क्षेममवाप्नोति सततं चाप्य तत्परः सिद्ध्यन्तुच्चाटनादिनि वस्तूनि सकलान्यपि एतेन स्तुवतां नित्यं स्तोत्रमात्रेण सिद्ध्यति तत्र न किञ्चिदपि विद्यते विना चाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमौ हरः कृत्वा निमन्त्रयामास सर्वमेवमिदौ शुभम् स्तोत्रं वै चण्डिकायास्तु गुह्यै चकारसः समाप्तिर्न च पुण्यस्य तायथावन्नियन्त्रणा सोऽपि क्षेममवाप्नोति सर्वमेवन्न संशयः कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम् यो निष्किलां विधायैनां नित्यै जपति सुस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने तस्तस्य भयं क्वापि हि जायते नापवृत्यो वशं याति कृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्न मिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन चाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि तत् प्रारभ्यमेव तत् ऐश्वर्यै यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परो मोक्षस्तूयते सा न किञ्जनैः इति श्रीभगवत्याकीलकस्तोत्रम्